अथ श्रीविष्णुसहस्रनामस्तोत्रम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायनमुवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनः पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कङ्कमर्चन्तः प्राप्नुयुर्मानवः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपनमुच्यते जन्तुर्जन्मसंसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चय नित्यं भक्त्या पुरुषमव्ययम् ध्यायं स्तुवन्नमस्यंश्च जलमानस्तमेव च। अनादिघनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं नित्यं सर्वदुःखादिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवद्भवम्। तेषां सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरच्चिनरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणं पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्यापिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव जगत्त्रये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिः परिगीतानि तानि वक्ष्यामि भूतये। विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतभूतभावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षत्रज्ञोऽक्षर एव च योगयोगविदां नेता प्रधानपुरुषेश्वरः। नारसिंहवपो श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुर्भूतादिव्यधिरव्ययः सम्भवो भावनो भरता प्रभवः प्रभुरीश्वरः। स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वरः अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेशो पद्मनाभो वरप्रभुः विश्वकर्मा मनुस्पष्टा स्थविष्ठस्थविरो ध्रुवः। अग्राह्यः शाश्वतः कृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रिकटुधाम पवित्रं मङ्गलं परम्। ईशानो प्रणतः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं सर्व विश्वरेता प्रजाभवः। अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिलमेयात्मा सर्वयोगविधिः श्रुतः वसुर्वशमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बन्धुर्विश्वयोनिः शुचिश्रवाः
अमृत शाश्वतस्थाणुर्वरारोह महातपः सर्वग सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदाभ्यङ्गो वेदाङ्गो विवेदित्वभिः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दंष्ट्र चतुर्भुजः राजिष्णुर्भोजनं भुक्ता सहिष्णुर्जगदादिजः अनघो विजयो जितः विश्वजोनिः पुनर्वसुः प्रांशुरमोघ सुतिरुर्चितः अतीन्द्रसङ्ग्रह सर्गो दुतात्मा नियमो यमः वेद्यो वैद्यसुधा जोगी धीरः माधवो मधुः प्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः मनिर्देश्य श्रीमान् आत्मा महादीर्घो महेश्वासो मुनिधर्ता श्रीवाससाङ्गतिः मनिरुद्धसुरानन्दो गोविन्दो गोविदाङ्पतिः मरीचिर्दमनोहंस सुपर्णो भुजगोत्तमः हिरण्यनाभसुतपः पद्मनाभ प्रजापतिः अमृत्यो सर्वनृसिंह सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः सहस्रा विस्मृतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमीशो निमिषहस्रग्नि वाचस्पतिर्गारधिः अग्रणीलगामणि श्रीमान्यवमेता समीरणः सहस्रमुद्रा विश्वकर्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रवर्तनः महासंवर्तको वह्निरनिरोधरणीधरः सुप्रसादप्रसन्नात्मा विश्वदुर्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जन्मनारायणो नरः असंख्यो प्रमेयात्मा विशिष्टः शिक्षकोत्सुचिः सिद्धार्थ सिद्ध संकल्प सिद्धिः सिद्धिसाधनः वृषायुषो विष्णुर्वृषभदर्भावृषोदरः वर्धनो वर्धमानश्च विविक्तस्तुतिसागरः शुभो दुर्धरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूपः शिखिष्टप्रकाशनः ओजस्तिर्विमलः प्रकाशात्मा प्रतापनः रुद्रषष्ठाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशो भानु सबिन्दुसुरेश्वरः औषधं जगतः सेतु सत्यधर्मः पराक्रमः भूमिकभव्यभवनाथ पवनः पावनो नरः कामः कामप्रदुकान्त कामप्रदप्रभुः जुगादिकृजुगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रविदनन्दने इष्टो विशिष्टशिष्टेश्वर शिखण्डीनः सुरसः क्रुद्धाकृतकर्ता विश्वबाहुर्महीधरः अर्चितः प्रथितः प्राणः प्रणतो वासवानुजः अपाग्निरधिष्ठानमप्रमतः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो परतो वायुवाहनः वासुदेवभानुरादिदेव पुरन्दरः अशोकस्तारणस्तारः सुरशौर्यजनेश्वरः अनुकूलस्नावर्तः पत्नीमध्मनिवीक्षणः पद्मनाभविन्द्राक्ष पद्मगर्भः शरीरभूत् महर्षिर्दुर्धात्मा महाक्षौगणध्वजः अतुलासरभो भीमः समाजज्ञो हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वीक्षरोहितो मार्गो हेतो दामोदरः सः महीधरो महाभागो वेगवान्योदासः उद्भवक्षपणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायोपस्थानः संस्थानस्थानदुर्वः परद्धि परमस्पष्टस्पृष्टपृष्टश्रेक्षणः रामो विराम विरजो मार्गो नेयो नयोनयः वीरशक्तिमतां श्रेष्ठो धर्मविदुत्तमः वैकुण्ठः पुरुषं प्राणं प्राणधर्मपतुः हिरण्यगर्भशत्रुघ्नो व्याप्तवायुर्भक्षयः जितुसुदर्शनकालः परमेष्ठिपरिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्थानो प्रमाणं विजनोद्वयम् अर्धनार्धो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूर्धर्मयोगो महामकरः नक्षत्राणिरक्षत्रिक्षमक्षामसमीनः जगद्यञ्चो महेज्यश्च क्रतुः शक्रं सदाङ्गतिः सर्वदर्शी योक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुब्रतः सुमुखः सूक्ष्मः सुभजः सुपदः स्रोः मनोहरो क्रोधः विरभावो विदारणः स्वापनं स्वशोऽव्यापी नैकात्मनेकर्मभूत्
वत्सरो वत्सलो वत्सीरत्नगर्भोधरेश्वरः धर्मगुरुधर्मी सदक्षरमक्षरम् अविज्ञातसहस्रांशुर्विधाता कृतलक्षणः भवस्तीरे सर्वस्त शिवभूतमहेश्वरः आदिदेव महादेव देशदेव गुरुः उत्तरगोत्रिगुप्ता ज्ञानगम्य पुरातनः शरीरभूतभूतभक्ता कवीन्द्रो मुनिदक्षिणः सोमवंकृतपः सोमः पुरुषिति पुरुषोत्तमः वीणयोदयसंधो दासरसंसुतं पतिः विनयिता साक्षी मुकुन्दविक्रमः अम्बोनिधिरनन्दान्मामोदधिसैन्दकः अजो महारस्वाभाव्योजिता मित्रप्रमोदनः आनन्दवन्दनोनन्दः सत्यधर्मात्रिविक्रमः महर्षिकपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रीदशाध्यक्षो महाशृङ्गकृतान्तकविदो महापराः गोविन्दः सुसेनः कनकाङ्गदी गहनो गुप्तश्चक्रगदाधरः वेदासंगजितः कृष्णो दृढः सङ्कर्षणच्युतः वरुणो वारुणो वृक्षो भगवान् भोगानन्दी वनमालिलायुधः आदित्यो ज्योतिरादित्य सहिष्णुवति सत्तमः सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिव्यसुरसर्वदुर्व्यासो वाचस्पतिरयोनिजः सन्न्यासमुच्चमसन्तो निष्ठा सन्धिपरायणम् शुभाङ्गसन्तिदसृष्टा कुमुदकुवलेशयः गोहितो गोपतिर्गोपुत्रसुभाक्ष्यो वृषप्रियः अनिवर्तिनिवृत्तात्मा संक्षिप्ताख्यमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीमती श्रीमताङ्गरः श्रीवास श्रीनिधि श्रीवामनः श्रीधरशिखर श्रेय श्रीमन्लोकत्रयाश्रयः सोक्षसङ्गसदानन्दो नन्द्यो ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सतकृति चिन्नसंशयः उदीर्णः सर्वतः चक्षुरनीशस्थिरः भूषयो भूषणो भूतिर्विशोकः सुवर्णासनः अर्चिस्मानर्चिभक्तिमो विशुद्धात्मा विशूधनः अनिरुद्धो प्रतिरतः प्रद्युम्नमितविक्रमः कालेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिया हरिः कामदेव कामपालः कामिकान्तकृतागमः अनिर्देश्य विष्णो वीरनन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मगुरु ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर् महायज्वा महायज्ञो महाहविः स्तभ्यः स्तब्धः स्तोत्रं स्तुतिस्तोत्रार्णप्रियः पूर्णः पुरैता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुदेवा वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाभिः सद्गति सत्कृति सद्दा सद्बुद्धि सत्परायणः सुरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतवासो वासुदेवः सर्वासु निलयो नरः दर्पः दर्पदो दृप्तो दुर्धरोद्धा पराजितः विश्वमूर्तिर्महामूर्तिर्नित्यमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तसमूर्तिसदाननः एकोनैकसभाकान्तिं जगत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवदनहेमाङ्गो वरङ्गश्चन्दनाङ्गदी वीरनामशून्यो धृताशीलचरः भवानी मानदो मान्यो लोकस्वामी त्रिलोकधरो सुमेधामे यदजोधन्य सत्यगणधाधराधरः तेजो वृषकृतिधरः सर्वसहस्रभुजाङ्गरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्विभः चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेदविवेकवान् समावर्तनिवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्गमो दुर्गमो दुर्गो दुराभासो दुरारिः शुभङ्गो लोकसारङ्गः सुसन्तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्घो वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महारथो महाकर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽयः अमृताश्वं सर्वतो मुखः
सुलभा सुभ्रता सिद्धा शत्रुजित् शत्रुतापनः निग्रहो दुर्गरसप्तश्चाण्डान्द्रानिशूदनः सहस्राक्षी सप्तजिह्व सप्तैधा सप्तवाहनः अमूर्तिरनघो चिन्त्योभयनाशनः अनुगृहतु सहस्तूल गुणगुण्यर्गुण महान् अधुरसुधृतस्वास्य ब्रह्मशोकं समर्धनः भारपुत्तलिजो योगी योगी सर्वकामदः आश्रमश्रवणक्षाम सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमैरागमः अपराजितः सर्वसौनियन्तानियमो यमः सत्त्ववांशत्य सत्यधर्मपरायणः अभिप्राय प्रियारोहप्रियवर्धनः विहाय सगतिर्ज्योतिर्सूर्यविभुः रविर्विलोचनः सूर्य सविता रविलोचनः अनन्तभूतभुवनैकचक्रजः हरिर्विघ्नसामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिलप्रियः स्वस्तितः स्वस्ति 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 दक्षिणः आरौद्रः कुण्डली चक्री विक्रमिर्जितशासनः शब्दादिकः शब्दशः शिशिरः सत्परीकरः अक्रूरः केशरो दक्षो दक्षिणाभ्यमिडाम्बरः विद्वत्तमविदवयः सम्यक्श्रवणकीर्तनः उत्तारणो श्रुतिः पुण्यदुःस्वप्ननाशनः विहारक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपनन्तस्त्रीविदमन्निर्भयापहः चतुरस्रो वीरात्मा विशोभ्यादिशो दिशः धनादिभूर्भुवो लक्ष्मी सुवीरुचिराङ्गदः जनमादिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहासः प्रदागरः ऊर्ध्वरसपदाचारः प्रणतः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युचरादिवः स्वस्वस्तुस्तारः सविता प्रपितामहः जज्ञपतिर्जज्वा जज्ञाज्ञवाहनः जज्ञादजज्ञमन्नमन्नादैव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दनः षष्ठाखिलिसापापनाशनः शङ्खमुन्नन्दकी चक्री सर्गधन्वाकराधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः ॐ नमः इति कीर्तनीयस्य केशवस्य महात्मनां सहस्रदिव्यानामशेषेण प्रकीर्तितम् जयेदं श्रुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुद्रेयश्च मानवः वेदान्तवो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शुक्रसुखं वाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम् भक्तिमान् च सदोत्थाय सुधिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेत प्रकीर्तयेत् यशः प्राप्नोति विपुलं यान्ति प्राधान्यमेव च अचलं श्रियमाप्नोति श्रियः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं यशश्च विन्दति भवत्यरोगगतिमान् गुणरूपज्ञान्वितः रोगार्तोमुच्यते रोगात् बद्धोमुच्येत बन्धनात् भयान्मुच्यते मुच्यतापन्नपावतः दुर्गान्यतितरत्यासु पुरुषोत्तमम् सुवर्णाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेवभक्तानां शुभं कुरुते क्वचित् जन्ममृत्युजराव्याधिभयं नैवोपजायते इमं स्तवमधियानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखशान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न समाश्चर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौस्तन्द्रार्कनक्षत्राखं दिशो भूर्महो दधिः वासुदेवस्य विजयेन विधृतानि महात्मनः शशुराश्वगन्धर्वं सदक्षुरगराक्षसं जगत्प्रसेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः शस्त्रं तेजोरमृतिः
वासुदेवर्मकन्याहु क्षत्रज्ञैव च सर्वागमानमाचार प्रथमं परिकल्पते आचार प्रभो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम् योगज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमिति सर्वं जनार्दनात् एको विष्णुर्महद्भूतं कृतं भूतान्यनेकशः त्रिलोकान्यभूतात्मा भूते विश्वभुरप्रियः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठञ्चत्पुरुषः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्रियं भजन्ति पुष्कराक्षं मते जानन्ति पराभवम् ॐ तत्सदिति श्रीमद्भारते शतसहस्रयं संहितायां वैयासिक्यां मानुषासनिके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णुर्दिव्यसहस्रनामस्तोत्रम्